सर्वमिदं ब्रह्म जीवो ब्रह्मैव नापरः तत्त्वमसि इति वेदान्तः एकं सत्यं चिदानन्दः। नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम्। जगतरहस्यं गूढं ध्यायन्ति सूर्यचन्द्रौ दिव्यमार्गं दर्शतः जीवनं नृत्यम् अनन्तं गायन्ति। कर्मणः फलं स्वीकृतं विरामं न कदाचित् चिन्तितं काल नयति सर्वं समं मृत्युः च जीवनं पुनः पुनः। परमानन्दं स्मरति। सर्वं खल्विदं ब्रह्म जीवो ब्रह्मैव न परः तत्त्वमसीति वेदान्तः एकं सत्यं चिदानन्दः। नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं
सत्यं शिवं सुन्दरं वदन्ति जगतः रहस्यं गूढं ध्यायन्ति सूर्यचन्द्रदिव्यं मार्गं दर्शयतः जीवनं नृत्यमनन्तं गायन्ति। ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः। ॐ नः जीवाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम्। ॐ नः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम्। वायुर्वहति मृदुं जीवनाय नदी वहन्ति नूतनं प्राणाय अग्निज्वलति दिव्यं प्रकाशाय धरा स्थिता धैर्यं स्थायित्वा कर्मणः फलं स्वीकृतं विरामं न कदाचित् चिन्तितं कालः नयति सर्वं समं मृत्युश्च जीवनं पुनः पुनः। ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः। धर्मः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम्। ओल्मः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम्। चक्राणि भ्रमन्ति अनन्ते प्रेम सृजति नूतनं क्षणं ते योगमार्गचैतन्यं दर्शयति आत्मा मुक्तं परमानन्दं स्मरति। सर्वं खल्विदं ब्रह्म जीवो ब्रह्मैव नापरतत्त्वमसीति वेदान्त एकं सत्यं चिदानन्द। नमस्ते शरणं ते अहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम्। ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः। धर्मं रक्षति रक्षितः कर्मं मुक्तिर्जीवत भवबन्धनं मोक्षाय सत्यं परमं धाम शून्यं शून्यस्थितं चेदानन्दं यत्र तत्र सप्तस्वरस्य माधुर्यं वेदस्य गानं सततम्। ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः।
सत्यं शिवं सुन्दरं वदन्ति, जगतरहस्यं गूढं ध्यायन्ति। सूर्यचन्द्रो दिव्यं मार्गं दर्शयतः जीवनोन्नृत्यमनन्तं गायन्ति। ॐ नमः परायण ज्योतिस्वरूपाय नमः। सर्वं मया समर्पितं शान्ति प्रजापते नमः। ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्मानन्दस्य गानं। वायुर्वहति मृदुं जीवनाय नदी वहन्ति नूतनं प्राणाय। ज्वलति दिव्यं प्रकाशाय धरा स्थिता धैर्यं स्थायित्वाय। कर्मणः फलं स्वीकृतं विरामं न कदाचित् चिन्तितं। कालनयति सर्वं समं मृत्युः च जीवनं पुनः पुनः। ॐ नमः परायण ज्योतिस्वरूपाय नमः। सर्वं मया समर्पितं शान्ति प्रजापते नमः। सर्वं खल्विदं ब्रह्म, जीवो ब्रह्मैव न परः। तत्त्वमसि इति वेदान्तः, एकोन् सत्यं चिदानन्दः। नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं। सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम्। ॐ नमः परायण ज्योतिस्वरूपाय नमः। सर्वं मया समर्पितं शान्ति प्रजापते नमः। धर्मं रक्षति रक्षितः, कर्ममुक्तिर्जीवतः। भवबन्धनमोक्षाय सत्यं परमं धाम। शून्यं शून्ये स्थितं चेत् आनन्दं यत्र तत्र च। सप्तस्वरस्य माधुर्यं वेदस्य गानं सततम्। ॐ नमः परायण ज्योतिस्वरूपाय नमः। सर्वं मया समर्पितं शान्ति प्रजापते नमः। सत्यं शिवं सुन्दरं वदन्ति, जगतरहस्यं गूढं ध्यायन्ति। सूर्यचन्द्रो दिव्यं मार्गं दर्शयतः जीवनं नृत्यमनन्तं गायन्ति। ॐ नमः परायण ज्योतिस्वरूपाय नमः। सर्वं मया समर्पितं शान्ति प्रजापते नमः।
प्रकाशायधरा स्थिता धैर्यं स्थायित्वाय तन्मनफलं स्वीकृतं विरामं न कदाचित् चिन्तितं कालनयति सर्वं समं मृत्युः च जीवनं पुनः पुनः ॐ नमः जीवना प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् चक्राणि भ्रमन्ति अनन्ते प्रेम सृजति नूतनं क्षणं ते योगमार्ग चैतन्यं दर्शयति मामुक्तं परमानन्दं स्मरति सर्वं खल्विदं ब्रह्म जीवो ब्रह्मैव न परः तत्त्वमसि इति वेदान्तः एकं सत्यं चिदानन्द नमस्ते शरणं तेऽहम् त्रिभुवनस्य पालनम् सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम् ॐ नमः परायणा ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः धर्मं रक्षति रक्षितः कर्मं मुक्तिर्जीवतः भवबन्धनं मोक्षाय सत्यं परमं धाम शून्यं शून्ये स्थितं चेतः आनन्दं यत्र तत्र च सप्तस्वरस्य माधुर्यं वेदस्य गानं सततम् स्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः सत्यं शिवं सुन्दरं वदन्ति जगतः रहस्यं गूढं ध्यायन् सूर्यचन्द्रो दिव्यमार्गं दर्श जीवनं नृत्यम् अनन्तं गायन् स्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानमा वायुर्वहति मृदुं जीवनाय नदी वहन्ति नूतनं प्राणाय ज्वलति दिव्यं प्रकाशाय धरा स्थिता धैर्यं स्थायित्वाय फलस्वीकृतं विरामं न कदाचित् चिन्तितं कालः सर्वं समं मृत्युः च जीवनं पुनः पुनः ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् चक्राणि भ्रमन्ति अनन्ते प्रेम सृजति नूतनं क्षणन्ते योगमार्ग चैतन्यं दर्शयति वममुक्तं परमानन्दं स्मरति सर्वं खल्विदं ब्रह्म जीवो ब्रह्मैव न परः
तत्त्वमसि इति वेदान्त एकं सत्यं चिदानन्दः नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम् ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्तिः प्रजापते नमः धर्मं रक्षति रक्षितः कर्मं मुक्तिर्जीवतः भवबन्धनं मोक्षाय सत्यं परमं धाम शून्ये स्थितं चेतः आनन्दं यत्र तत्र च सप्तस्वरस्य माधुर्यं वेदस्य गानो सततम् ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः सत्यं शिवं सुन्दरं वदन्ति जगतः रहस्यं गूढं ध्यायन् सूर्यचन्द्रो दिव्यमार्गं दर्शयतः जीवनं नृत्यमनन्तं गायन्ति ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानं वायुर्वहति ऋतुं जीवनाय नदी वहन्ति नूतनं प्राणाय अग्नि ज्वलति दिव्यं प्रकाशाय धरा स्थिता धैर्यं स्थायित्वाय कर्मणः फलं स्वीकृतं विरामं न कदाचित् चिन्तितं कालयति सर्वं समं मृत्यु च जीवनं पुनः पुनः ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानं चक्राणि भ्रमन्ति अनन्ते प्रेमसृजति नूतनं क्षणं ते योगमार्ग चैतन्यं दर्शय आत्मा मुक्तं परमानन्दं स्मरति सर्वं खल्विदं ब्रह्म जीवो ब्रह्मैव नापर तत्त्वमसीति वेदान्त एकं सत्यं चिदानन्दः नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम् ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः
त्वमसीति वेदान्त एकमसत्यं चिदानन्दर नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम् ॐ नमः परायणाय ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः धर्मं रक्षति रक्षित कर्मं मुक्तिर्जीवत भवबन्धनं मोक्षाय सत्यं परमं धाम शून्यं शून्यस्थितं चेतानन्दं यत्र तत्र च सप्तस्वरस्य माधुर्यं वेदस्य गानं सततम् ॐ नमः पराज्योति स्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः सत्यं शिवं सुन्दरं वदन्ति जगतः रहस्यं गूढं ध्यायन्ति सूर्यचन्द्रदिव्यं मार्गं दर्शयता जीवननृत्यमनन्तम् ॐ परायणाय ज्योति स्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः प्राणाय अग्निजवति दिव्यं प्रकाशाय धरास्थिता धैर्यं स्थायित्वाय कर्मणः फलं स्वीकृतं विरामं न कदाचित् चिन्तितं कालः नयति सर्वं समं मृत्युश्च जीवनं पुनः पुनः ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानं चक्राणि भ्रमन्ति अनन्ते प्रेम सृजति नूतनं क्षणन्ते योगमार्गचैतन्यं दर्शयति आत्ममुक्तं परमानन्दं स्मरति नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम् ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः धर्मं रक्षति रक्षित कर्मं मुक्तिर्जीवत भवबन्धनं मोक्षाय सत्यं परमं धाम शून्यं शून्ये स्थितं चेत आनन्दं यत्र तत्र च सप्तस्वरस्य माधुर्यं वेदस्य गानं सततम् ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः
सुन्दरं वदन्ति जगतः रहस्यं गूढं ध्यायन् सूर्यचन्द्रो दिव्यमार्गं दर्शत जीवनं नृत्यम् अनन्तं गायन्ति ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानं वायुर्वति मृदुं जीवनाय नदी वहन्ति नूतनं प्राणाय अग्निज्वलति दिव्यं प्रकाशाय धरा स्थिता धैर्यं स्थायित्वाय कर्मणा फलं स्वीकृतं विरामं न कदाचित् चिन्तितं कालः नयति सर्वं समम् मृत्युश्च जीवनं पुनः पुनः ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानं चक्राणि भ्रमन्ति अनन्ते प्रेम सृजति नूतनं क्षणं ते योगमार्गचैतन्यं दर्शय आत्मा मुक्तं परमानन्दं स्मरति सर्वं खल्विदं ब्रह्म जीवो ब्रह्मैव न परः तत्त्वमसि इति वेदान्तः एकं सत्यं चिदानन्दः नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम् ॐ नमः परायण ज्योति स्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः धर्मं रक्षति रक्षितः कर्मं मुक्तिर्जीवतः भवबन्धनं मोक्षाय सत्यं परमं धाम शून्यं शून्ये स्थितं चेत् आनन्दं यत्र तत्र च सप्तस्वरस्य माधुर्यं वेदस्य गानं सततम् ॐ नमः परायण ज्योति स्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः सत्यं शिवं सुन्दरं वदन्ति जगतरहस्यं गूढध्यायन्ति सूर्यचन्द्रो दिव्यं मार्गं दर्शयथा जीवनं नृत्यमनन्तं गायन्ते ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् वायुर्वहति मृदुं जीवनाय नदी वहन्ति नूतनं प्राणाय अग्निज्वलति दिव्यं प्रकाशाय धरा स्थिता धैर्यं स्थायित्वाय कर्मणा फलं स्वीकृतं विरामं न कदाचित् चिन्तितं कालः नयति सर्वं समं मृत्यु च जीवनं पुनः पुनः ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् चक्राणि भ्रमन्ति अनन्ते प्रेमः सृजति नूतनं क्षणं ते योगः मार्गः चैतन्यं दर्शयति आत्मा मुक्तं परमानन्दं स्मरति
जीवो ब्रह्मैव न परः तत्त्वमसि इति वेदान्तः एकं सत्यं चिदानन्दः नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम् ॐ नमः परायणा ज्योतिस्वरूपाय मम सर्वं मया समर्पितं शान्ति प्रजापते नमः धर्मं रक्षति रक्षितः कर्मं मुक्तिर्जीवतः भवबन्धनं मोक्षाय सत्यं परमं धाम शून्यं शून्ये स्थितं चेतानन्दं यत्र तत्र च सप्तस्वरस्य माधुर्यं वेदस्य गानं सततम् ॐ नमः परायणा ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः सत्यं शिवं सुन्दरं वदन्ति जगतः रहस्यं गूढं ध्यायन् सुररिछन्दो दिव्यं मार्गं दर्शयतः जीवं नृत्यम् अनन्तं गायन्ति ॐ नमः जीवना प्रणमामि अस्तित्वा हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् वायुर्वति मृदुं जीवनाय नदीवो हन्ति नूतनं प्राणाय अग्नि ज्वालति दिव्यं प्रकाशाय धरा स्थिता धैर्यं स्थायित्वाय कर्मणफलं स्वीकृतं विरामं न कदाचित् चिन्तितं कालनैति सर्वं समं मृत्यु च जीवनं पुनः पुनः नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् सर्वं खल्विदं ब्रह्मा जीवो ब्रह्मैव न परः तत्त्वमसि इति वेदान्तः एकं सत्यं चिदानन्दः नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम् ॐ नमः परायणा ज्योतिस्वरूपाय नमः सर्वं समर्पितं शान्ति प्रजापते धर्मं रक्षति रक्षितः कर्मं मुक्तिर्जीवतः भवबन्धनं मोक्षाय सत्यं परमं धाम शून्यं शून्ये स्थितं चेतः आनन्दं यत्र तत्र च सप्तस्वरस्य माधुर्यं वेदस्य गानं सततम् ॐ
शिवं सुन्दरं वदन्ति जगतः रहस्यं गूढं ध्यायन् सूर्यचन्द्रौ दिव्यं मार्गं दर्शयतः जीवनं नृत्यम् अनन्तं गायन्ति। ॐ नमः परायणा ज्योतिस्वरूपाय नमः सर्वं माया समर्पितं शान्ति प्रजापते नमः। ॐ नमः रडाने प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानं वायुर्वहति मृदुं जीवना नदी वहन्ति नूतनं प्राणाय अग्निज्वलति दिव्यं प्रकाशाय धरा स्थिता धैर्यं स्थायित्वाय यर्मणः फलं स्वीकृतं विरामं न कदाचित् चिन्तितं कालः नयति सर्वं सममं मृत्युश्च जीवनं पुनः पुनः। ॐ नमः परायणा ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते। चक्राणि भ्रमन्ति अनन्ते प्रेमः सृजति नूतनं क्षणन्ते योगः मार्गचैतन्यं दर्शयति आत्मा मुक्तं परमानन्दं स्मरति। सर्वं खल्विदं ब्रह्म जीवो ब्रह्मैव न परः तत्त्वमसि इति वेदान्तः एकं सत्यं चिदानन्दः। नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम्। ॐ नमः परायणा ज्योति स्वरूपाय नमः सर्वं माया समर्पितं शान्ति प्रजापते नमः। धर्मं रक्षति रक्षितः कर्मं मुक्तिर्जीवतः भवबन्धनं मोक्षाय सत्यं परमं धाम। शून्यं शून्ये स्थितं चेतः आनन्दं यत्र तत्र च सप्तस्वरस्य माधुर्यं वेदस्य गानं सततम्। ॐ नमः परायणा ज्योति स्वरूपाय नमः सर्वं माया समर्पितं शान्ति प्रजापते नमः। सत्यं शिवं सुन्दरं वदन्ति जगतः रहस्यं गूढं ध्यायन्ति सूर्यचन्द्रौ दिव्यं मार्गं दर्शयतः जीवनं नृत्यमनन्तं गायन्ति। ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम्। ॐ नमः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम्। वायुर्वहति मृदुं जीवनाय नदी वहन्ति नूतनं प्राणाय अग्निज्वलति दिव्यं प्रकाशाय धरा स्थिता धैर्यं स्थायित्वाय कर्मणः फलं सविकृतं विरामं न कदाचित् चिन्तितं कालः नयति सर्वं समं मृत्युश्च जीवनं पुनः पुनः। मम जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम्। चक्राणि भ्रमन्ति अनन्ते प्रेम सृजति नूतनं क्षणं ते योगः मार्गः चैतन्यं दर्शयति आत्मा मुक्तं
परमानन्दं स्मरति सर्वं खल्विदं ब्रह्मो जीवो ब्रह्मैव नापरः तत्त्वमसि इति वेदान्ता एकं सत्यं चिदानन्दा नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम् ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः धर्मं रक्षति रक्षिता कर्मं मुक्तिर्जीवता भवबन्धनं मोक्षाय सत्यं परमं धाम शून्यं शून्ये स्थितं चेतानन्दं यत्र तत्र च सप्तस्वरस्य माधुर्यं वेदस्य गानं सततम् ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्तिः प्रजापते नमः सत्यं शिवं सुन्दरं वदन्ति जगतरहस्यं गूढं ध्यायन्ति सूर्यचन्द्रो दिव्यं मार्गं दर्शयता जीवनं नृत्यम् अनन्तं गायन्ति ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्तिः प्रजापते नमः प्रणमास्ति कृतायानं मे अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानं वायुर्वहति मृदुं जीवनाय नदी वहन्ति नूतनं प्राणम् अग्निं ज्वलति दिव्यं प्रकाशाधरा स्थिता धैर्यं स्थायित्वा कर्मणा फलं स्वीकृतं विरामं न कदाचित् चिन्तितं कालः नयति सर्वं समं मृत्युश्च जीवनं पुनः पुनः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्तिः प्रजापते नमः चक्राणि भ्रमन्ति अनन्ते प्रेम सृजति नूतनं क्षणं ते योगः मार्गः चैतन्यं दर्शयति आत्मा मुक्तं परमानन्दं स्मरति खल्विदं ब्रह्म जीवो ब्रह्मैव नापरः तत्त्वमसि इति वेदान्तः एकं सत्यं चिदानन्दः नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम् ॐ नमः परायण
जीवनं पुनः पुनः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् चक्राणि भ्रमन्ति अनन्ते प्रेम सृजति नूतनं क्षणं ते योगमार्ग चैतन्यं दर्शन आत्मा मुक्तं परमानन्दं स्मरति सर्वं खल्विदं ब्रह्म जीवो ब्रह्मैव न परः तत्त्वमसीति वेदान्तः एकं सत्यं चिदानन्दः नमस्ते शरणं तेऽहं त्रिभुवनस्य पालनं सत्यं शिवं सुन्दरं निर्मलज्ञानं कारणम् ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः धर्मं रक्षति रक्षिता कर्मं मुक्तिर्जीवता भवबन्धनं मोक्षाय सत्यं परमं धाम शून्यं शून्ये स्थितं चेतानन्दं यत्र तत्र च सप्तस्वरस्य माधुर्यं वेदस्य गानं सततम् ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः सत्यं शिवं सुन्दरं वदन्ति जगतः रहस्यं गूढं ध्यायन्ति सूर्यचन्द्रदिव्यं मार्गं दर्शयतः जीवनं नृत्यमनन्तं गायन्ति ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः ॐ नः जीवाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् ॐ नः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् वायुर्वहति मृदुं जीवनाय नदी वहन्ति नूतनं प्राणाय अग्निज्वलति दिव्यं प्रकाशाय धरा स्थिता धैर्यं स्थायित्वा कर्मणा फलं स्वीकृतं विरामं न कदाचित् चिन्तितं कालः नयति सर्वं समं मृत्युच्च जीवनं पुनः पुनः ॐ नमः परायण ज्योतिस्वरूपाय नमः सर्वं मया समर्पितं शान्ति प्रजापते नमः धर्मः जीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् ॐ महाजीवनाय प्रणमामि अस्तित्वाय हृदयस्य स्पन्दने अस्ति ब्रह्माण्डस्य गानम् चक्राणि भ्रमन्ति अनन्ते प्रेम सृजति नूतनम्
आत्मा मुक्तं परमानन्दं स्मरति।